ॐ नमो भगवते वासुदेवाय चतुर्दशोऽध्यायः श्रीभगवानुवाच परम् भूयः प्रवक्ष्यामि ज्ञानानाम् ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानोपाश्रित्य मम धर्ममागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भम् दधाम्यहम् सम्भवः सर्वभूतानाम् ततो भवति भारत सर्वयो निष्कौन्तेय मूर्तयः सम्भवन्ति याः तासाम् महद्योनिरहम् बीजप्रदक्षिता सत्त्वम् रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहि नमव्यम् तत्र सत्त्वम् निर्मलत्वात् प्रकाश कनमामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्तमस्तज्ज्ञानजम् विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वम् सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्यतु तमः प्रमादे सञ्जयत्युत् रजस्तमश्चाभिभूयः सत्त्वम् भवति भारत रजः सत्त्वम् तमश्चैव तमः सत्त्वम् रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञायम् ज्ञानम् यदा तदा विद्याद्विवृद्धम् सत्त्वमित्युत् लोभ प्रवृत्तिरारम्भ कर्मणामशमस्प्रहा रजस्येतानि जायन्ते विवृद्धे भरतरशव अपrakashो प्रवृत्तिश्च प्रमादो मोहेवच तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन यदा सत्वे प्रवृद्धे तु प्रलयं याति देहभ्रत तत्तो तदोत्तम विदां लोका नमलान् प्रतिपद्यते रजसी प्रलय जायते तथा प्रलीन स्तमसी मूलो निषिजाते कर्मण सुतुस्त्त्क निर्मल फलम रजसस्तुम दुखम तमस फलम सत्जाते ज्ञानम रजसो लोभे चोह तमसो भवतो ज्ञानमेवच ऊर्धम गच्छन्ति सत्स्था मध्य ठंडी राज जगन्य गुणवृत्तिस्था अदो गतिमसा नान्यम गुणेभ्य कर्ता यदा दृष्टा पश्य गुणेभ्य परम वेत्ती मध्वाव सोधि गति गुणा गुणानेता नीत्री देश देयसमुद्भवान् जन्म अर्जुनोवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् तीतो भवति प्रभो हिमाचारः कथं कथञ्चैतां स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टिसम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा गुणावर्तन्त इत्येव योगतिष्ठतिनेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रादिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान गुणान् समति इत्येतान ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम हममृतस्य मृतस्य वेस्यच शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासुप्रियात् ब्रह्म विद्याया योगशास्त्री श्री कृष्णानंद संवारे गुणत्रय विभाग योग नाम चतुर्दशोध्यायः